एक मिनट, ये घूम रहा है शायद। हो गया मुझे लगता है। ओके। नमस्कार सभी को। क्या क्या आप लोग मुझे सुन पा रहे हैं सभी? प्रकाश जी कुछ कमेंट लिखे तो मुझे पता चलेगा कि आप सुन पा रहे हैं। हाँ, नमस्ते प्रकाश जी। तो अभी कोई समस्या हो तो आप मुझे कहिए, और मैं अपना व्याख्यान हिंदी में करूँगा तो ठीक है ना, कि संस्कृत में करूँ? आप कैसे कहेंगे वैसे? कथम कुर्मः संस्कृतेन कुर्मः वा सरल संस्कृतेन कुर्मः? प्रकाश जी भवतः यथा सूचनं भवेत् तदनुसारम् अहं करोमि। मम ध्वनिः सम्यक् आगच्छति खलु? भवान् लिखतु प्रकाश जी। ध्वनिः सम्यक् अस्ति। एवञ्च संस्कृतेन शक्यते किल कर्तुम्? वाह, समीचीनं। तर्हि अहं संस्कृतेन एव करोमि। मित्राणि, अद्य भवन्तः सर्वे जानन्ति एव यत् संस्कृतभाषया निबद्धाः अनेके ग्रन्थाः भारतीयज्ञानपरम्परायाः आधारभूताः वर्तन्ते। तत्र च सर्वाधिकं महत्त्वं वर्तते वेदस्य। किन्तु अनन्तरमपि यत्किमपि ज्ञानम् उद्भूतं तत्सर्वमपि वेदमूलकम् अथवा वेद उपोद्बलकं वेदपोषकम् एव अस्ति इति वयं पारम्परिकाः मन्यामहे। अनन्तरं नैकाः ज्ञानशाखाः फलिताः पुष्पिताश्च जाताः। गणितं, शिल्पकला, रसायनशास्त्रम्, अन्यान्यपि नैकानि शास्त्राणि पठनपाठनपरम्परायामपि आगतानि। पुनश्च तेषां विकासः अस्माकं भारते जातः। दुर्दैवात् इदानीं शिल्पकला अथवा अर्थशास्त्रं, गणितम् एतेषां पठनपाठनस्य परम्परा इदानीं पूर्णरूपेण अद्य न उपलभ्यते। किन्तु ये पारम्परिकाः संस्कृतविश्वविद्यालयाः सन्ति तेषु अथवा गुरुकुलानि सन्ति, तेषु प्रामुख्येन दर्शनशास्त्राणाम् अध्ययनं भवति। दर्शनशास्त्राणाम् अध्ययनस्य परम्परा अक्षुण्णतया अद्यावधि चलति। तथैव व्याकरणशास्त्रस्य परम्परापि अक्षुण्णतया अद्यापि उपलभ्यते। तथैव साहित्यं,
पुनश्च कानिचन गुरुकुलानि सङ्गीतकलायाः अपि पाठनं कुर्वन्ति, अतः सङ्गीतकलायाः अपि तथा परम्परा वर्तते। आयुर्वेदस्य अपि तादृशी परम्परा वर्तते। एतावन्तः विषयाः संस्कृतज्ञानपरम्परायाः ये विषयाः सन्ति ते अद्यापि साङ्गोपाङ्गम् अधीयन्ते, अध्याप्यन्ते। तत्र उद्भटाः विद्वांसः अपि सन्ति। ते स्वस्य सम्पूर्णं जीवनम् एकैकं शास्त्रम् एकैकस्य शास्त्रस्य कृते समर्पितवन्तः वर्तन्ते। अस्यां परम्परायां व्याकरणमपि अन्यतमद् वर्तते। तस्य विषये वयम् अद्य कञ्चित् वार्तालापं कुर्मः। क्षणमात्रमेव। तर्हि व्याकरणशास्त्रस्य अध्ययनं बहुधा यदा केचन नूतनाः छात्राः पारम्परिकविश्वविद्यालयं प्रविशन्ति तदा तत्र विश्वविद्यालयेषु नैके विकल्पाः उपलभ्यन्ते। साहित्यमस्ति, व्याकरणमस्ति, दर्शनमस्ति। तत्र किं पठनीयं? यतोहि तस्मिन् काले तु एतानि सर्वाणि नामानि एव भवन्ति। तत्र व्याकरणस्य अध्ययनम् इत्युक्ते प्रत्यक्षं किम् अध्ययनं भवति? वेदस्य अध्ययनम् इत्युक्ते प्रत्यक्षं किम् अध्ययनम् इति बालाः न जानन्ति। किम् अध्ययनं, पुनश्च तत् किमर्थं कर्तव्यं, तेन कृतेन कः लाभः भविष्यति, वयं किं ज्ञास्यामः, तादृशं ज्ञातुं किं मम रुचिः वर्तते वा इत्यादयः नैके प्रश्नाः भवन्ति। अतः अद्यतनव्याख्याने प्रामुख्येन वयम् एतदेव चर्चयामः यत् व्याकरणम् इत्युक्ते किं। यदि व्याकरणं कश्चित् पठति तर्हि किं पठति इति एव वयं चिन्तनम्। अतः व्याकरणस्य विभिन्नाः पक्षाः ये सन्ति तेषां स्वल्पं परिचयं वयम् अद्य प्राप्स्यामः। अहम् 8 यावत् एतस्य विषये व्याख्यानं करिष्यामि। अनन्तरं यदि प्रकाश जी अनुमन्यते इच्छति तर्हि कतिपयप्रश्नान् अपि विलिख्य सः प्रेषयति। यदि प्रेक्षकाणां केचन प्रश्नाः स्युः तर्हि तेषु द्वित्राणां प्रश्नानां विषये चर्चा अपि भवितुम् अर्हति। सर्वादौ व्याकरणम् अस्ति किम् इति चेत् व्याकरणं वेदाङ्गमस्ति, पुनश्च व्याकरणं दर्शनमपि अस्ति, पुनश्च व्याकरणं शास्त्रमपि अस्ति। इदानीं यदा वयं वदामः व्याकरणं वेदाङ्गमस्ति तदा वेदाङ्गम् इत्युक्ते किम् इति किञ्चित् चिन्तनीयं भवति। वेदाः खलु भारतीयज्ञानपरम्परायाः मूलानि वर्तन्ते। एवञ्च वेदानां निरन्तरं रक्षणं स्यात्, वेदानां निरन्तरम् अध्ययनं स्यात्। तदर्थं भारतीयसमाजे महान् यत्नः जातः। वेदानां संरक्षणार्थं वेदानाम् अर्थबोधः निरन्तरं तस्य अर्थबोधस्य परम्परा स्यात्, यथावत् अर्थबोधः स्यात्। तदर्थं नैके विद्वांसः अस्यां परम्परायां यतितवन्तः सन्ति, प्रयत्नं कृतवन्तः सन्ति। अतः तस्मिन्नेव यत्ने एकः भागः भवति यत् वेदानां कतिचन अङ्गानि कल्पितानि, कतिचन वेदानाम् अङ्गभूतानि शास्त्राणि कल्पितानि। तेषां शास्त्राणां यदि सूक्ष्मम् अध्ययनं क्रियते तर्हि वेदानाम् अध्ययने सौकर्यं भवति, वेदानाम् अर्थबोधे सौकर्यं भवति, वेदानां प्रत्यक्षयागे विनियोगे सौकर्यं भवति। तर्हि तादृशानि यानि शास्त्राणि सन्ति तेषु अन्यतमत् शास्त्रं वर्तते व्याकरणशास्त्रम्। अतः व्याकरणं वेदाङ्गमस्ति। व्याकरणे शब्दानाम् उपदेशः कृतः, साधुशब्दः कः, असाधुशब्दः कः, कस्य शब्दस्य कः अर्थः इत्येव चिन्तनं व्याकरणशास्त्रे भवति। एवञ्च ये वेदाः सन्ति ते अपि शब्दमयाः सन्ति इति कारणेन व्याकरणं वेदानाम् अर्थस्य ज्ञाने अत्यन्तम् उपकारकं भवति। तस्मादेव
व्याकरणं किञ्चित् वेदाङ्गमस्ति। पुनश्च व्याकरणं किञ्चित् दर्शनमपि अस्ति। वयं जानीमः यत् दर्शनानि इति यदा उच्यते, भारतीयदर्शनम् इति उच्यते, प्रामुख्येन तत्र नवानां दर्शनानां चर्चा भवति। तत्र आस्तिकदर्शनानि षड् दर्शनानि सन्ति, एवञ्च नास्तिकदर्शनानि त्रीणि सन्ति। तत्र बौद्धदर्शनं, जैनदर्शनं, चार्वाकदर्शनम् इति। एवञ्च आस्तिकदर्शनानि इत्युक्ते वेदस्य प्रामाण्यं यानि दर्शनानि स्वीकुर्वन्ति तानि आस्तिकदर्शनानि सन्ति। तेषां तानि षड् संख्याकानि वर्तन्ते। तत्र साङ्ख्यं, योगः, एवञ्च न्यायः, वैशेषिकम्, एवञ्च पूर्वमीमांसा, उत्तरमीमांसा। किन्तु एतानि एव भारतीयदर्शनानि इति स्थितिर्नास्ति। एतानि भारतीयदर्शनेषु प्रमुखानि वर्तन्ते। अन्यानि अपि भारते बहूनि दर्शनानि विकसितानि। तेषु एव व्याकरणम् अपि किञ्चित् दर्शनम् अस्ति, व्याकरणदर्शनं। अतः व्याकरणं किञ्चित् दर्शनमपि अस्ति। सर्वदर्शनसङ्ग्रहे अपि व्याकरणदर्शनस्य उल्लेखः अस्ति। व्याकरणदर्शनस्य सृष्टिप्रक्रियाविषये ये प्रमुखाः सिद्धान्ताः, दर्शनदृष्ट्या ये प्रमुखाः सिद्धान्ताः सन्ति, तेषां चर्चा तत्र सर्वदर्शनसङ्ग्रहे वर्तते। एवञ्च वाक्यपदीयं नामकं यः ग्रन्थः अस्ति, तत्र प्रामुख्येन व्याकरणशास्त्रस्य दार्शनिकपक्षः उल्लिखितः वर्तते। वयं वैयाकरणः शब्दब्रह्म सर्वोपरि मन्यामहे। शब्दब्रह्म सर्वोपरि वर्तते। समग्रमपि एतत् जगत् शब्दब्रह्मणः एव विवर्तः अस्ति इति वयं वदामः। तत्र शब्दः अस्ति, पुनः अर्थः अस्ति। एवं शब्दार्थत्वेन शब्द अर्थयोः द्वन्द्वं वर्तते। एवञ्च तदेव द्वन्द्वं सर्वं विश्वमपि व्याप्नोति इति अस्माकं दार्शनिकं चिन्तनं वर्तते। एवञ्च शब्दः नित्यः अस्ति, एवञ्च शब्दः स्फोटरूपः अस्ति इत्यादयः अस्माकं वैयाकरणानां दार्शनिकाः सिद्धान्ताः सन्ति। पुनश्च दर्शनं किञ्चित् शास्त्रमपि अस्ति। शास्त्रम् इत्युक्ते येन अनुशासनं भवति अथवा शासनं भवति। शासनं नाम उपदेशः भवति, येन तद् शास्त्रम् इति उच्यते। एवञ्च दर्शनमस्ति किञ्चित् शास्त्रं, यतोहि दर्शने व्याकरणमस्ति किञ्चित् शास्त्रं, यतोहि व्याकरणे कश्चन उपदेशः वर्तते। कस्य उपदेशः वर्तते इति चेत् शब्दोपदेशः वर्तते। शब्दानाम् उपदेशं व्याकरणं करोति। इदानीं प्रश्नः भवति, शब्दः इत्युक्ते किं? कः नाम शब्दः? सामान्यजनाः यं ध्वनिं शृण्वन्ति तमेव शब्दं मन्यन्ते, तमेव शब्दं वदन्ति। अतः यदि कोऽपि बालः बहु निरन्तरं वार्तालापं कुर्वन् भवति, तदा वयं वदामः, भोः शब्दं मा कुरु इति वयं वदामः। यतोहि ध्वनिः एव शब्दः इति सामान्यचिन्तनमस्ति शब्दस्य विषये। किन्तु शास्त्रकाराणां तद्विषये किञ्चित् भिन्नं मतमस्ति। शास्त्रकाराणां दृष्ट्या यस्य उच्चारणेन बुद्धौ अर्थस्य प्रत्ययः भवति तं शास्त्रकाराः शब्दं मन्यन्ते। यस्य उच्चारणेन बुद्धौ अर्थस्य प्रत्ययः भवति, अर्थस्य बोधः भवति, सः शब्दः अस्ति इति वैयाकरणानां मतं वर्तते। एतस्य उपरि पादः मास्तु। इदानीं चिन्तयामः, कस्य उच्चारणेन बुद्धौ अर्थस्य प्रत्ययः भवति? पदस्य उच्चारणेन अपि भवति, अतः पदं शब्दः। पुनश्च वाक्यस्य उच्चारणेन अपि भवति, अतः वाक्यमपि शब्दः। व्याख्यानस्य श्रवणेन अपि बुद्धौ अर्थस्य प्रत्ययः भवति, अतः सम्पूर्णं व्याख्यानमपि शब्दः। एषः शब्दः ध्वनिद्वारा अभिव्यक्तः भवति।
स्वयं ध्वनिः शब्दः नास्ति। क्वचित् एषः शब्दः सङ्केतद्वारा अपि व्यक्तः भवति। उदाहरणार्थं यदि अहम् एवं यदि करोमि तर्हि तेनापि कश्चन शब्दः व्यक्तः भवति। एतस्य अर्थं वयं जानीमः। एवं शब्दः अक्षरैः लेखनद्वारा अपि अभिव्यक्तः भवितुम् अर्हति, सङ्केतद्वारा अपि अभिव्यक्तः भवितुम् अर्हति, ध्वनिद्वारा अपि अभिव्यक्तः भवितुम् अर्हति। अतः ध्वनिः शब्दः नास्ति, किन्तु ध्वनिद्वारा यः अभिव्यक्तः भवति सः शब्दः अस्ति इति शास्त्रकाराः वदन्ति। इदानीं शास्त्रकाराणां मते शब्दाः कति विधाः? तर्हि शब्दाः द्विविधाः सन्ति, साधुशब्दाः, असाधुशब्दाः। तर्हि व्याकरणशास्त्रस्य विषयः कः इति चेत् केवलं साधुशब्दानाम् उपदेशः। ये साधुशब्दाः सन्ति तेषामेव उपदेशं व्याकरणशास्त्रं करोति, असाधुशब्दानाम् उपदेशं व्याकरणशास्त्रं न करोति। तर्हि कः नाम साधुशब्दः? अस्माभिः तु बहवः शब्दाः प्रयुज्यन्ते, किं ते सर्वेपि साधुशब्दाः न सन्ति? तर्हि शिष्टाः यं शब्दं प्रयुञ्जते सः साधुशब्दः। येषां शब्दानां प्रयोगं शिष्टाः कुर्वन्ति ते सर्वेपि साधुशब्दाः। शिष्टाः इत्युक्ते के शिष्टाः इति चेत् ये स्वार्थविरहिताः भवन्ति, एवञ्च ये परिग्रहं न कुर्वन्ति, येषां ऋषितुल्यं जीवनं भवति, पुनश्च कस्मिंश्चित् शास्त्रे ये पारङ्गताः भवन्ति, तादृशाः जनाः भवन्ति शिष्टाः। अतः शिष्टाः यस्य शब्दस्य प्रयोगं कुर्वन्ति अथवा येषां शब्दानां प्रयोगं कुर्वन्ति ते एव साधुशब्दाः। तेषामेव अनुशासनम् अथवा उपदेशं व्याकरणशास्त्रं करोति। इदानीं संस्कृतव्याकरणशास्त्रस्य यदि चिन्तनं कुर्मः तर्हि संस्कृतभाषायां शब्दाः कति विधाः सन्ति इति चेत् द्विविधाः सन्ति। संस्कृते लौकिकाः शब्दाः सन्ति, पुनश्च वैदिकाः शब्दाः सन्ति। एवञ्च व्याकरणशास्त्रम् इत्युक्ते बहुभिः जनैः संस्कृतव्याकरणं लिखितं। तेषु कतिपयव्याकरणानि द्वयोः अपि उपदेशं कुर्वन्ति, लौकिकशब्दस्य पुनश्च अथवा लौकिकशब्दानां पुनश्च वैदिकशब्दानाम्। एवं द्वयोः अपि उभयेषामपि शब्दानाम् उपदेशं कतिपयव्याकरणानि कुर्वन्ति। एवञ्च वेदाङ्गत्वेन यस्य गणना वर्तते तद् व्याकरणं नाम पाणिनिमुनि विरचितं व्याकरणं। तत्र उभयोः अपि शब्दयोः उपदेशः वर्तते। इदानीं पुनः एकः प्रश्नः भवति, यत् वैदिकाः शब्दाः लौकिकाः शब्दाः इति उक्तं, तर्हि किं वैदिकां संस्कृतं पुनश्च लौकिकं संस्कृतं पूर्णतया भिन्नं वर्तते उत वा समानं वर्तते इति चेत् वैदिकं संस्कृतं लौकिकसंस्कृतात् पूर्णतया भिन्नं नास्ति। वैदिकाः शब्दाः लौकिकाः शब्दाः तत्र बहुविधं साम्यमपि वर्तते, किन्तु कश्चन भेदः अपि अस्ति। कतिपय सामान्यतया वैदिक्यां भाषायां रूपसमृद्धिः अधिका वर्तते। तत्र वर्तमानानि बहूनि रूपाणि अनन्तरतमकाले लोके बहु प्रसिद्धानि न अभवन्। अतः तादृशी विशिष्टरूपसमृद्धिः अस्माभिः वैदिकसाहित्ये दृश्यते। तस्यापि उपदेशं व्याकरणशास्त्रं करोति। अतः शब्दोपदेशः एव व्याकरणशास्त्रस्य कार्यम्। इदानीम् अत्यन्तं संक्षेपेण व्याकरणस्य अध्ययनेन के लाभाः भवन्ति इति चिन्तयामः।
व्याकरणस्य अध्ययनेन विविधाः लाभाः भवन्ति। केचन पारमार्थिकाः लाभाः, केचन व्यावहारिकाः लाभाः। पारमार्थिकाः लाभाः के? तर्हि यथा पूर्वमेव उक्तं व्याकरणं किञ्चित् वेदाङ्गमस्ति, अतः वेदस्य अर्थज्ञाने व्याकरणम् अत्यन्तम् आवश्यकं भवति। अतः व्याकरणस्य अध्ययनेन वेदानाम् अर्थज्ञाने सुलभता भवति। अर्थं ज्ञात्वा यदा वयं वेदं पठामः तदा एव वेदानां रक्षणमपि भवति। पुनश्च पूर्वमेव उक्तं यत् वेदाः व्याकरणं किञ्चित् दर्शनमपि अस्ति, अतः दर्शनस्य दृष्ट्या यदि चिन्तनं कुर्मः तर्हि व्याकरणस्य अध्ययनेन मोक्षस्य प्राप्तिः अपि भवितुम् अर्हति। महर्षि अथवा महावैयाकरणेन भर्तृहरिणा उक्तं व्याकरणस्य विषये यत् तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितम् इत्यादि। अतः पुनश्च अन्यत्रापि सः उक्तवान् अस्ति, इयं सा मोक्षमाणानाम् अजिह्मा राजपद्धतिः। व्याकरणं कश्चन राजमार्गः अस्ति, यः मार्गः अस्मान् बहु सरलतया, अजिह्मः इत्युक्ते अकुटिलः सरलः राजमार्गः अस्ति मोक्षं प्रापयितुं। मोक्षम् एषः राजमार्गः प्रापयति इति। अतः एते सर्वेपि व्याकरणस्य अध्ययनस्य पारमार्थिकाः लाभाः सन्ति। इदानीं व्यावहारिकाः लाभाः के इति चेत् सर्वत्र एव उक्तं यत् भाषायां कति शब्दाः सन्ति? अपरिमिताः शब्दाः, असङ्ख्येयाः, अपरिगणनीयाः शब्दाः सन्ति। इदानीम् एतेषां सर्वेषामपि साधुशब्दानां ज्ञानं यदि अस्माभिः केनापि लघुना उपायेन करणीयं तर्हि तदर्थम् एक एव मार्गः इति चेत् व्याकरणशास्त्रम्। अतः व्याकरणशास्त्रेण वयं स्वल्पेन कालेन सर्वेषामपि साधुशब्दानां ज्ञानं प्राप्तुं शक्नुमः। अनन्तरं व्याकरणस्य अध्ययनं यदि सम्यक् क्रियते तर्हि अन्यशास्त्रेषु अपि अस्माकं प्रवेशः सुलभः भवति। अतः अस्मासु एका उक्तिः अपि भवति यत् काणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम्। अतः पाणिनीयं नाम व्याकरणं सर्वेषां शास्त्राणामपि उपकारकं भवति। एवञ्च यदा वयं व्याकरणं सम्यक् पठामः तदानीं कः शब्दः साधुः अस्ति, कः शब्दः असाधुः अस्ति इत्यपि अस्माकं विवेकः जागर्ति। तेन यदा वयम् अभिव्यक्तिं कुर्मः संस्कृतभाषया, लिखिता अभिव्यक्तिः वा भवेत्, मौखिकी वा अभिव्यक्तिः भवेत्, तत्र वयं साधुशब्दानां सम्यक् प्रयोगं कर्तुं क्षमाः भवामः। अनन्तरं कतिपयक्लिष्टानि रूपाणि इत्युक्ते बहु प्रयोगः येषां रूपाणां नास्ति, यानि रूपाणि अतिप्रसिद्धानि न सन्ति, तादृशरूपाणामपि प्रयोगे वयं लीलया क्षमाः भवामः। लीलया तेषां प्रयोगं कर्तुं शक्नुमः, शुद्धतया अपि प्रयोगं कर्तुं शक्नुमः। एवञ्च नूतनकाव्य, कथा, उपन्यासादि रचयितुम् अस्मासु एकं धैर्यमपि उत्पन्नं भवति। अतः व्याकरणशास्त्रं बहु उपकारकं भवति संस्कृताध्येतॄणां कृते इति वयं वक्तुं शक्नुमः। इदानीं व्याकरणस्य रचनाकाराः के इति किञ्चित् चिन्तयामः। संस्कृतव्याकरणं नैकैः वैयाकरणैः लिखितं वर्तते। तत्र पारम्परिकं मतम् एवं वर्तते यत् स्वयं ब्रह्मा व्याकरणशास्त्रस्य प्रथमः प्रवक्ता आसीत्। तदनन्तरं द्वितीयः प्रवक्ता इत्युक्ते ब्रह्मणः शिष्यः आसीत् बृहस्पतिः, अतः द्वितीयः प्रवक्ता बृहस्पतिः जातः। एवञ्च बृहस्पतेः शिष्यः आसीत् स्वयम् इन्द्रः, अतः बृहस्पतिः इन्द्राय व्याकरणशास्त्रम् अध्यापितवान् आसीत्। एवञ्च
व्याकरणशास्त्रस्य प्रथमः संस्कर्ता इन्द्रः अस्ति इति मन्यते। संस्कर्ता इत्युक्ते व्याकरणं किं करोति? शब्दानाम् उपदेशं करोति। इदानीं शब्दानाम् उपदेशः कथं कर्तव्यः? आरम्भे प्रतिपदपाठद्वारा शब्दानां साधुशब्दानाम् उपदेशः क्रियते स्म, किन्तु प्रतिपदपाठः अत्यन्तं प्रदीर्घा प्रक्रिया अस्ति। प्रतिपदपाठः इत्युक्ते संस्कृते यावन्तः अपि साधुशब्दाः सन्ति सर्वेषामपि साधुशब्दानां मुखतः उच्चारणम् एव प्रतिपदपाठः, किन्तु एषा प्रक्रिया तु बहु दीर्घा भवति। अतः इन्द्रेण काचित् विनूतना प्रक्रिया आरब्धा साधुशब्दानाम् उपदेशार्थम्। अतः इन्द्रः एव भाषायाः व्याकरणसंस्कृतभाषायाः प्रथमः संस्कर्ता इति वदन्ति, अथवा प्रकृतिप्रत्ययविभागस्य कल्पना प्रथमम् इन्द्रेण आरब्धा इति उच्यते। इदानीं प्रकृतिप्रत्ययविभागः इत्यादि किम् अस्ति इति किञ्चित् अग्रे अहं पुनः वदिष्यामि। संस्कृते अत्यन्तं प्रसिद्धं यद् व्याकरणमस्ति तद् पाणिनेः महर्षेः व्याकरणं वर्तते। सामान्यतया तस्य इतिहासः पाणिनेः अथवा तस्य कालः इत्यादि बहु स्पष्टं नास्ति, किन्तु अन्यूनं सः 2500-शतवर्षपूर्वम् आसीत् इति मतम् एकं सर्वेषामपि वर्तते। पाणिनेः अनन्तरमपि सर्ववर्म इति कश्चन कातन्त्रव्याकरणं प्रणीतवान् आसीत्। अनन्तरं चन्द्रगोमी चान्द्रव्याकरणं प्रणीतवान्। अनन्तरं पाल्यकीर्तिः शाकटायनतन्त्रं विरचितवान्, जैनशाकटायनतन्त्रम् इति। भोजदेवेन सरस्वतीकण्ठाभरणम् इति किञ्चित् व्याकरणं रचितं। हेमचन्द्राचार्येण अत्यन्तं प्रसिद्धं सिद्धहैम शब्दानुशासनं प्रणीतं वर्तते। जैनाः प्रामुख्येन एतदेव व्याकरणम् इतोपि पठन्ति, तस्य महती पठनपाठनपरम्परा इतोपि अस्ति। एवञ्च अनुभूतिस्वरूपाचार्यः सारस्वतव्याकरणं प्रणीतवान्। वोपदेवः मुग्धबोधव्याकरणं परिणीतवान्। इत्थं पाणिनेः पूर्वमपि अनेके वैयाकरणाः व्याकरणशास्त्राणि प्रणीतवन्तः। पाणिनेः अनन्तरमपि अनेके वैयाकरणाः विभिन्नानि संस्कृतव्याकरणानि लिखितवन्तः सन्ति। इदानीम् अस्माभिः तु अद्य पाणिनीयव्याकरणस्य विषये एव अधिकं चर्चनीयं वर्तते। इदानीं पाणिनिना व्याकरणशास्त्रं लिखितम् इत्युक्ते व्याकरणस्य के ग्रन्थाः तेन लिखिताः? पाणिनिना व्याकरणशास्त्रस्य 5 ग्रन्थाः लिखिताः इति सामान्यतया वयं चिन्तयितुं शक्नुमः। तेषु अपि कश्चन ग्रन्थः केनापि अन्येन लिखितः इत्यादि भिन्नभिन्नमतानि अपि सन्ति, किन्तु वयं सामान्यतया एवं वदामः यत् 5 ग्रन्थाः पाणिनेः सन्ति। एकः ग्रन्थः वर्तते अष्टाध्यायीसूत्रपाठः, अपरः वर्तते धातुपाठः, तृतीयः वर्तते गणपाठः, चतुर्थः वर्तते उणादिसूत्रपाठः। यथा मया पूर्वमुक्तं, केचन वदन्ति यत् अयं ग्रन्थः शान्तनवेन विरचितः वर्तते। कश्चन शान्तनवः एतं ग्रन्थं प्रणीतवान्, उणादिसूत्रपाठः। केचन वदन्ति अयं पाणिनिप्रणीतः वर्तते। पुनश्च लिङ्गानुशासनमपि पाणिनिना प्रणीतम्। अस्यपि पुनः कर्ता स्वयं पाणिनिः अस्ति नास्ति इत्यादि विभिन्नाः वादाः वर्तन्ते, किन्तु एते 5 ग्रन्थाः पाणिनेः ग्रन्थाः इति वयं पाणिनीयव्याकरणपरम्परायाः अत्यन्तम् आधारभूताः इति 5 ग्रन्थाः सन्ति इति वयं वदामः। तत्रापि अष्टाध्यायीसूत्रपाठः अत्यन्तं प्रमुखः 5 अपि ग्रन्थेषु। एवञ्च ये अन्ये ग्रन्थाः सन्ति ते अस्यैव अष्टाध्यायीसूत्रपाठस्य परिशिष्टरूपाः सन्ति इति सामान्यतया वयं वक्तुं शक्नुमः। इदानीम् अष्टाध्यायीसूत्रपाठे किम् अस्ति तर्हि अष्टाध्यायीसूत्रपाठे सूत्राणि सन्ति। वस्तुतः एतस्य ग्रन्थस्य नाम एव कथयति यत् अत्र 8 अध्यायाः, एवञ्च प्रत्येकम् अध्याये 4 पादाः, प्रत्येकमपि अध्याये 4 पादाः। एवञ्च प्रत्येकं पादे कतिपयसूत्राणि, कुत्रचित् 70 सूत्राणि, कुत्रचित् शताधिकानि सूत्राणि अपि भवन्ति, कुत्रचित्
उपचत्वारिंशत् सूत्राणि अपि भवन्ति। एवं उपचतुस्सहस्रं सूत्राणि अष्टाध्यायीसूत्रपाठे वर्तन्ते। एतेषां सूत्राणामेव गभीरम् अध्ययनं वयं पाणिनीयव्याकरणपरम्परायां कुर्मः। धातुपाठे किं वर्तते? धातुपाठे धातूनां सर्वेषामपि धातूनां सूची वर्तते। सर्वेषामपि धातूनां सङ्ग्रहः धातुपाठे वर्तते। पुनः तेऽपि धातवः विभिन्नेषु गणेषु विभक्ताः तत्र दृश्यन्ते। इदानीं धातुः इत्युक्ते किम् इति किञ्चित् अनन्तरम् अहं बोधयामि। गणपाठे किं वर्तते? गणपाठे कतिपय प्रातिपदिकानां सङ्ग्रहः वर्तते इति वयं वक्तुं शक्नुमः। अष्टाध्याय्यां कतिपयसूत्राणि सन्ति, तद् सम्बन्धी गणाः गणपाठे द्रष्टुं शक्यन्ते। यथा एकं सूत्रम् अष्टाध्याय्यां वर्तते, सर्वादीनि सर्वनामानि। तस्य अर्थः भवति सर्वादयः शब्दाः ये सन्ति तेषां सर्वनामसंज्ञा वर्तते। तत्र जिज्ञासा भवति, भोः सर्वादयः शब्दाः के? अस्यां जिज्ञासायां जातायाम् अस्माभिः गणपाठः द्रष्टव्यः। गणपाठे कश्चन सर्वादिगणः अस्ति। तत्र सर्वादिगणे के शब्दाः अन्तर्भवन्ति इति सर्वमपि उल्लिखितं भवति। उणादिसूत्रपाठे किं वर्तते? उणादिसूत्रपाठे उणादीनाम् उण् इत्यादयः केचन प्रत्ययाः, तेषां प्रत्ययानां विधानम् उणादिसूत्रपाठे वर्तते। तत्रापि पुनः कतिपयशतं सूत्राणि सन्ति। वस्तुतः अष्टाध्याय्यामपि प्रत्ययाः विहिताः सन्ति, उणादिसूत्रपाठे अपि प्रत्ययाः विहिताः सन्ति। किन्तु उणादिसूत्रपाठे ये वर्तमानाः ये प्रत्ययाः सन्ति ते बहु अधिकेभ्यः धातुभ्यः प्रसक्ताः न भवन्ति। कश्चन प्रत्ययः पञ्चभ्यः धातुभ्यः एव प्रसक्तो भवति, कश्चन केवलम् एकस्मादेव धातोः प्रसक्तः भवति। अतः बहूनां शब्दानां सिद्धिः तैः प्रत्ययैः न भवति। तादृशाः ये केचन प्रत्ययाः ते उणादिसूत्रपाठे सङ्गृहीताः वर्तन्ते। लिङ्गानुशासने किं वर्तते? लिङ्गानुशासने संस्कृतभाषायां वर्तमानाः के शब्दाः स्त्रीलिङ्गे सन्ति, के पुल्लिङ्गे सन्ति, के वा नपुंसकलिङ्गे सन्ति, के शब्दाः स्त्रीपुंसोः उभयत्र स्त्रीलिङ्गे पुंलिङ्गे च वर्तन्ते इत्यादि विषयः लिङ्गानुशासने चर्चितः वर्तते। इदानीं पाणिनीयव्याकरणपरम्परा इति कश्चन शब्दः अस्ति। पाणिनीयं व्याकरणं, पाणिनीयं व्याकरणम् इत्युक्ते किं? तर्हि पाणिनिना यत् प्रणीतं व्याकरणं तदेव सर्वं पाणिनीयं व्याकरणम् इति वयं वक्तुं न शक्नुमः। एते पञ्चग्रन्थाः ये उपरि उक्ताः ते ग्रन्थाः सर्वेपि पाणिनीयव्याकरणे आधारभूताः ग्रन्थाः तु सन्ति एव, किन्तु तेन सह पाणिनेः पश्चाद्वर्ती आचार्यः कात्यायनः आसीत्। तेन वार्तिकानि विरचितानि। तर्हि तानि वार्तिकानि अपि पाणिनीयव्याकरणपरम्परायाम् अत्यन्तं महत्त्वभूतानि वर्तन्ते। पुनश्च कात्यायनात् परं महर्षिः पतञ्जलिः व्याकरणमहाभाष्यस्य रचनाम् अकरोत्। तर्हि व्याकरणमहाभाष्ये याः काश्चन चर्चाः भवन्ति ताः सर्वाः अपि चर्चाः अत्यन्तं महत्त्वपूर्णाः सन्ति पाणिनीयव्याकरणपरम्परायाम्। एतैः त्रिभिः मुनिभिः, पाणिनिना, पुनश्च कात्यायनेन, पुनश्च महर्षिणा पतञ्जलिना यत्किमपि व्याकरणसाहित्यं प्रणीतं तत्सर्वं मिलित्वा पाणिनीयव्याकरणम् इति उच्यते। एतत् सर्वमपि साहित्यं पाणिनीयव्याकरणस्य अत्यन्तं महत्त्वपूर्णं साहित्यं वर्तते। ततः परमपि बहवः ग्रन्थाः विरचिताः, किन्तु एते त्रयः ग्रन्थाः मुनिप्रणीताः ग्रन्थाः सन्ति। तस्मात् एतेषां महत्त्वम् अत्यधिकं वर्तते। तस्मादेव पाणिनीयं व्याकरणं यदस्ति तत् त्रिमुनिव्याकरणम् इति नाम्ना प्रसिद्धं वर्तते। इदानीं सद्यैव उक्तं यत् कात्यायनेन वार्तिकानि प्रणीतानि। तर्हि वार्तिकं किं भवति?
वार्तिकस्य स्वतन्त्रम् अस्तित्वं स्वतन्त्रा सत्ता नास्ति। किञ्चित् सूत्रमाश्रित्य, पाणिनेः किञ्चित् सूत्रमाश्रित्य तत्रैव इतोपि किञ्चित् स्पष्टीकरणाय कतिपयवार्तिकानि तत्रैव सूत्रमाश्रित्य एव विरचितानि सन्ति। कतिपयवार्तिकानि सूत्रार्थे किञ्चित् आधिक्यमपि कुर्वन्ति। अतः तादृशानि वाक्यानि एव वार्तिकानि इति उच्यन्ते। सर्वाणि वार्तिकानि कात्यायनेन एव प्रणीतानि इति वयं वक्तुं न शक्नुमः। अन्येपि केचन वार्तिककाराः सन्ति। एवञ्च वस्तुतः व्याकरणमहाभाष्ये यथा मया उक्तं, महर्षिपतञ्जलिना व्याकरणमहाभाष्यं विरचितं। व्याकरणमहाभाष्ये पाणिनेः सूत्राणाम् अत्यन्तं विस्तीर्णव्याख्या वर्तते। सूत्रव्याख्यासमये एव महर्षिः पतञ्जलिः वार्तिकानामपि, सूत्रसम्बद्धानां वार्तिकानामपि व्याख्यानं करोति। ततः एव वार्तिकानि वयं प्राप्नुमः। अतः वार्तिकानां तथा स्वतन्त्रसत्ता नास्ति। पुनः महर्षिणा पतञ्जलिना यद् व्याकरणमहाभाष्यं कृतं तत्रापि नैके नूतनाः विचाराः पाणिनिना महर्षिणा पतञ्जलिना कृताः सन्ति। तेषाम् अत्यन्तम् अधिकं महत्त्वं व्याकरणशास्त्रे वर्तते। एवञ्च व्याकरणशास्त्रे एवम् उक्तिः अपि अस्ति, उत्तरोत्तरं मुनीनां प्रामाण्यम्। इत्युक्ते महर्षि पतञ्जलिः व्याकरणशास्त्रस्य अत्यन्तं प्रमाणभूतः आचार्यः अस्ति। एवञ्च तथैव कात्यायनः, तथैव महर्षिः पाणिनिः। किन्तु पतञ्जलेः यत्किमपि तत्र अवदानमस्ति, प्रदानमस्ति व्याकरणशास्त्रे, तत् अत्यन्तं महत्त्वपूर्णं वर्तते। व्याकरणमहाभाष्यस्य एव अन्यान्यपि शास्त्राणि सन्ति। तानि शास्त्राणि आश्रित्य अपि भाष्याणां रचना जाता। किन्तु महाभाष्यं तु एतदेकमेव। यतोहि अत्र नैकेषामपि दार्शनिकतत्त्वानामपि बीजानि निहितानि सन्ति। एवञ्च एतद् अत्यन्तं विस्तीर्णमपि वर्तते। अस्तु, इदानीं पाणिनीयव्याकरणपरम्परायाम् अथवा पाणिनीयव्याकरणं किं भवति, त्रिमुनिव्याकरणं भवति इति इदमिदानीम् उक्तं। यतोहि तत्र महर्षेः पाणिनेः, महर्षेः कात्यायनस्य, एवञ्च महर्षेः पतञ्जलेः यत्किमपि साहित्यमस्ति तदत्यन्तं प्रमाणभूतं साहित्यम् एतस्य पाणिनीयव्याकरणपरम्परायाः वर्तते। किन्तु तत् अनन्तरमपि पाणिनीयव्याकरणपरम्परा इदानीं यावत् अद्यावधि अक्षुण्णा वर्तते। गुरुशिष्यपरम्परया अद्यापि नैके जनाः व्याकरणशास्त्रं पठितवन्तः सन्ति। ते पुनश्च स्वशिष्यान् इदानीं पाठयन्तः अपि सन्ति, अध्यापयन्तः अपि सन्ति। अतः अस्यां परम्परायां काले काले अत्यन्तं महत्त्वपूर्णानां ग्रन्थानां प्रणयनमपि जातं। तेषु एतेषाम् उपरि उक्ताः ये त्रयः ग्रन्थकाराः, तेषां यत्किमपि प्रदानं वर्तते तथैव अत्यन्तं महत्त्वपूर्णं प्रदानं महावैयाकरणस्य भर्तृहरेः वर्तते। भर्तृहरिणा वाक्यपदीयम् इति कश्चन ग्रन्थः विरचितः। तत्र दार्शनिकपक्षः व्याकरणशास्त्रस्य विस्तरेण विकासितः वर्तते, अस्माकं पुरतः आनीतः वर्तते। तदनन्तरं वामनजयादित्याभ्यां काशिकाग्रन्थः विरचितः। भट्टोजीदीक्षितस्य वैयाकरणसिद्धान्तकौमुदी, एवञ्च वरदराजाचार्यस्य लघुसिद्धान्तकौमुदी, नागेशभट्टस्य परिभाषेन्दुशेखरः, कौण्डभट्टस्य वैयाकरणभूषणसारः, एते केचन ग्रन्थाः अत्यन्तं महत्त्वपूर्णाः ग्रन्थाः सन्ति। अन्येपि सन्ति, किन्तु एते विशेष उल्लेखम् अर्हन्ति, तादृशाः एते ग्रन्थाः। इदानीं व्याकरणशास्त्रे सूत्राणि सन्ति इति उक्तं। सूत्रं किं भवति, सूत्रस्य स्वरूपं कीदृशं भवति? सूत्रं वस्तुतः वाक्यमेव भवति, किन्तु तद् अत्यन्तम् अर्थगर्भितं भवति, पुनश्च अत्यन्तं स्पष्टं। यद्यपि तत्र अल्पानामेव शब्दानाम् अक्षराणां प्रयोगः, तथापि तत्र स्पष्टता तावत् अत्यधिका भवति। किन्तु केचन अस्मादृशाः मन्दबुद्धयः भवन्ति, तेषामेव ज्ञाने, सूत्रार्थज्ञाने कष्टं भवति। तत्रैव
उपरि उक्ताः ये ग्रन्थाः तत्र याः टीकाः व्याख्याः सन्ति तासां साहाय्यं वयं स्वीकुर्मः। इदानीं व्याकरणशास्त्रं शब्दस्य उपदेशं करोति इति अस्माभिः उक्तं। तर्हि शब्दस्य उपदेशं कथं करोति इति किञ्चित् चिन्तयित्वा वयम् उपसंहारं प्रति गच्छामः। तर्हि शब्दोपदेशं व्याकरणशास्त्रं करोति तत्र त्रयः स्तराः चिन्तयितुं शक्यन्ते। प्रथमः स्तरः अस्ति वर्णस्तरः। कतिचन कार्याणि वर्णस्तरीयानि कार्याणि व्याकरणशास्त्रे भवन्ति। कश्चन वर्णः यदा कस्यचित् विशिष्टस्य वर्णस्य सन्निधौ आयाति तदा कानिचन परिवर्तनानि वर्णेषु परिवर्तनानि भवन्ति। द्वित्वं क्वचित् भवति, अथवा कश्चन आगमः भवति, अथवा कश्चन आदेशः, एकस्य वर्णस्य स्थाने अपरस्य वर्णस्य आगमनं भवति। तादृशानि कार्याणि वर्णकार्याणि इति वयं वक्तुं शक्नुमः। ये विभिन्नाः वर्णाः सन्ति तत्र पदानाम् अथवा शब्दानाम् अर्थविषयकं चिन्तनं न भवति इति विशेषतया अस्माभिः ध्यातव्यं। यथा सन्धिकार्याणि सन्ति। अहं प्रत्यक्षं सूत्राणि कथं भवन्ति इत्यादि न, किन्तु व्याकरणशास्त्रे किं किम् अस्ति इति एकं सामान्यं परिचयं यावता सारल्येन शक्यते तावता सारल्येन कारयितुं प्रवृत्तः अस्मि। इतोपि अहं 10 निमेषान् यावत् वदिष्यामि। अनन्तरम् अन्ते क्षणद्वयं मिनिट् द्वयं यदि कोऽपि प्रश्नः भवति अथवा चर्चा भवति तर्हि यदि प्रकाशमहोदयः इच्छति तर्हि तद्विषयकं वयं शङ्कासमाधानं प्रश्नोत्तरमपि वयं चिन्तयिष्यामः। तर्हि वर्णकार्ये सन्धिकार्यम् एकेन उदाहरणेन वदामि। यथा तथा इति कश्चन शब्दः, एव इति कश्चन शब्दः, तथा एव। इदानीम् एते द्वे पदे यदा अत्यन्तं समीपम् आगच्छतः तदानीं तथा इत्यत्र वर्तमानस्य आकारस्य स्थाने, एव इत्यत्र वर्तमानस्य एकारस्य स्थाने, एवं द्वयोः वर्णयोः स्थाने ऐकारस्य आदेशः कर्तव्यः इति उक्तमस्ति। तेन तथैव इति एवं प्रकारेण सन्धिसहितं वयम् उच्चारणं कर्तुं शक्नुमः। तथैव, इत्यपि, इति अपि, इत्यपि। इदानीम् अत्र तथा इत्यस्य पदस्य कः अर्थः, एव इत्यस्य पदस्य कः अर्थः इत्यादि चिन्तनम् अस्माभिः न क्रियते। तथा एव अथवा रमा एव अथवा रमा एति यः कोऽपि शब्दः भवेत्, आकारः ततः परम् एकारः यदि आयाति तर्हि तत्र किञ्चित् कार्यं भवति। तद् अर्थनिरपेक्षं केवलं वर्णसापेक्षं, तत्र केचन विशिष्टाः वर्णाः यदा एकस्य अनन्तरम् एकम् एवं क्रमेण आयान्ति तदा तत् कार्यं करणीयम् इति तादृशाः नियमाः सन्ति। एषः अस्ति नियमानां वर्णस्तरः। एतानि सर्वाणि कार्याणि वर्णस्तरे भवन्ति। कस्यचित् एकस्य वर्णस्य स्थाने अपरस्य वर्णस्य आगमनं, कस्यचित् आगमस्य आगमनं, कस्यचित् वर्णस्य लोपः इत्यादिकानि कार्याणि वर्णस्तरे भवन्ति। द्वितीयः स्तरः यः अस्ति सः पदस्तरः इति वक्तुं शक्यते, अथवा प्रकृतिप्रत्ययस्तरः इति वक्तुं शक्यते। अस्मिन् स्तरे शब्दस्वरूपाणाम् अर्थचिन्तनमपि अस्माभिः क्रियते। प्रकृतिप्रत्ययविभागः वस्तुतः पूर्वं यदुक्तं व्याकरणशास्त्रं लघुना उपायेन सर्वेषामपि साधुशब्दानां बोधं कारयति। कथं कारयति? अयं लघु उपायः कः? अयं लघु उपायः प्रकृतिप्रत्ययविभागः एव। इत्युक्ते यानि परिणतानि पदानि भाषायाम् उपयुज्यन्ते, येषां परिणतपदानां भाषायां प्रयोगः क्रियते, तेषु पदेषु
एकम् उदाहरणं वयं स्वीकुर्मः। इदानीं रामस्य इति किञ्चित् पदं भाषायां प्रयुज्यते। तर्हि रामस्य इत्यस्य पदस्य इतोपि यदि विश्लेषणं विभाजनं करणीयं, चिन्तयतु रामो ग्रामं गच्छति इति वाक्यं, तस्य विभाजनं वयं कुर्मः। कथं कुर्मः? रामः इति एकं पदं, ग्रामम् इति अपरं पदं, गच्छति इति तृतीयं पदम्, एवं कुर्मः। किन्तु पुनः तत्र रामपदं यदस्ति तस्यापि यदि विभाजनं करणीयं तर्हि कथं कर्तुं शक्यते? तर्हि तस्य एकः प्रकारः तु अस्ति यत् र आ म अ विसर्गः, एवं प्रकारेण वयं रामशब्दस्य विश्लेषणं कर्तुं शक्नुमः। किन्तु अत्र अर्थपूर्णघटकाः न सन्ति। अतः रामस्य अथवा रामः इत्यस्य अर्थपूर्णघटकेषु यदि विभाजनं करणीयं तर्हि कथं शक्यते? तर्हि प्रकृतिप्रत्ययविभागद्वारा शक्यते। अतः कतिपयवर्णानां समूहरूपा प्रकृतिः भवति, कतिपयवर्णसमूहरूपः तत्र प्रत्ययः भवति। इदानीं प्रकृतिप्रत्ययनिर्धारणं कथं भवति? तर्हि प्रायेण प्रकृतिप्रत्ययनिर्धारणं भवति किमुच्यते, अन्वयव्यतिरेकाभ्यां भवति। अन्वयव्यतिरेकाभ्यां कथं भवति द्रष्टव्यम्। इदानीं यथा रामस्य इति पदमस्ति तथैव संस्कृतभाषायाम् अनेकानि पदानि सन्ति। रामस्य, गणेशस्य, सुरेशस्य, दिनेशस्य, राजेशस्य, वृक्षस्य, हस्तस्य, गजस्य इत्यादीनि पदानि सन्ति। सर्वाणि स्वतन्त्राणि भिन्नानि पदानि, सर्वेषामपि अर्थः भिन्नः, किन्तु सर्वेषु अपि पदेषु स्य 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 इति भागः दृश्यते। एवञ्च यः रामस्य, गणेशस्य इत्यादयः ये शब्दाः, यः तेषाम् अर्थः, तस्य अर्थस्य कश्चन अंशः अपि समानः अस्ति। सम्बन्धः इति अंशः सर्वत्र दृश्यते। रामस्य, गणेशस्य, हस्तस्य, गजस्य सर्वत्र सम्बन्धः इति अर्थः अपि दृश्यते। अतः सम्बन्धः इति अर्थः स्य इत्यस्य प्रत्ययस्य अस्ति इति एवं प्रकारेण निर्णयं कुर्वन्ति। एवं प्रत्ययस्य निर्णयः जातः। तथैव प्रकृतेः निर्णयः अपि भवति। यथा रामस्य, गणेशस्य, हस्तस्य, गजस्य, कर्णस्य इत्यादयः शब्दाः सन्ति, तथैव रामस्य, रामेण, रामायां, रामाणां, रामाभ्याम् इत्यादयः शब्दाः अपि सन्ति। रामस्य, रामेण, रामाभ्याम् इत्यादयः सर्वेपि भिन्ना भिन्नाः शब्दाः, तेषाम् अर्थः अपि भिन्नः, किन्तु एतेषाम् अर्थः सर्वथा भिन्नः। तत्र कश्चन अर्थस्य अंशः समानः वर्तते। दशरथपुत्रः इति अर्थः सर्वत्रापि अस्ति। पुनः राम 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 इति पदावलीपि वर्णानुकूलिपि काचित् सर्वत्र दृश्यते। अतः राम इति यः वामतः वर्तमानः भागः सः प्रकृतिः, एवञ्च स्य इति दक्षिणतः वर्तमानः यः भागः सः प्रत्ययः इति एवं प्रकारेण वैयाकरणैः विभाजनं क्रियते। एवञ्च प्रत्ययस्य अर्थं पृथक् अवगच्छन्ति, प्रकृतेः अर्थं पृथक् अवगच्छन्ति। अनन्तरं प्रकृतिप्रत्ययसंयोगस्य कञ्चित् विधिं चिन्तयन्ति, केचन नियमाः भवन्ति। तदनुसारेण यदा प्रकृतिप्रत्ययसंयोगः भवति तदा भाष्ये भाषायां प्रयोगार्हाणां पदानां निष्पत्तिः भवति इति एवं प्रकारेण प्रक्रियां वैयाकरणाः प्रदर्शयन्ति। अतः एतदेकमस्ति। तदनन्तरं प्रत्ययानां विभिन्नाः प्रकाराः, प्रकृतेः द्वौ प्रकारौ, प्रकृतेः प्रकारौ ईषत् स्पृष्ट्वा अग्रे गच्छामः। प्रकृतेः द्वौ प्रकारौ, कौ प्रकारौ? एकः प्रकारः प्रातिपदिकम्, एकः प्रकारः धातुः। यस्यां प्रकृतौ क्रियांशस्य ज्ञानं भवति सः धातुः इति सामान्यतया वयं वक्तुं शक्नुमः। एवञ्च यस्यां प्रकृतौ क्रियांशस्य बोधः न भवति सा प्रकृतिः प्रातिपदिकम् इति वयं वक्तुं शक्नुमः। यथा पठति अथवा गच्छति इत्यादिषु पठ गच्छ इति यः भागः, खादति इत्यत्र खाद् भागः, तेन भागेन काचित् क्रिया अस्माभिः ज्ञाता भवति। अतः अत्र पठ खाद् इत्यादिकं यदस्ति तद् धातुः अस्ति इति वयं वक्तुं शक्नुमः। एवञ्च रामः, दिनेशः, गणेशः, अत्र या प्रकृतिः अस्ति राम, दिनेश, गणेश इत्यादि, ततः क्रियांशस्य ज्ञानं न भवति इति हेतोः सा प्रकृतिः प्रातिपदिकम् इति उच्यते। पुनः धातुभ्यः प्रसञ्जनीयाः प्रत्ययाः पृथक् सन्ति। प्रातिपदिकेभ्यः ये अस्माभिः प्रसङ्गतुं शक्यन्ते तादृशाः प्रत्ययाः, एवं विभिन्नाः प्रत्ययाः व्याकरणशास्त्रे उक्ताः। इति प्रत्ययाः एव वस्तुतः व्याकरणशास्त्रस्य हृदयमस्ति।
प्रकृतिप्रत्ययसंयोगेन कथं पदानि निष्पद्यन्ते इति सर्वं वयं तत्रैव ज्ञातुं शक्नुमः। इतः परम् अस्माभिः वर्णस्तरः दृष्टः, अनन्तरं पदस्तरः, प्रकृतिप्रत्ययस्तरः इति वक्तुं शक्नुमः, सः अपि दृष्टः। ततः परं यः तृतीयः स्तरः अस्ति सः कथं यथा प्रकृतिः प्रत्ययेन सह संयुक्ता भूत्वा कथं पदानि निष्पादयति इति एकः पक्षः जातः। इदानीं पदानि अपि अन्यैः पदैः सह संयुक्तानि भवितुम् अर्हन्ति। तदेव स एव समासः इति उच्यते। यदा एकं पदम् अपरेण पदेन सह संयुक्तं भूत्वा किञ्चित् नूतनं पदं सृजति, सः समासः इति वयं वक्तुं शक्नुमः। एवञ्च विभिन्नाः समासाः उक्ताः। समासे किं भवति, समासे काचित् विशिष्टा शक्तिः अस्ति। केनचित् उदाहरणेन तस्मात् कारणात् समासप्रयोगः, समासस्य बहु स्पष्टं सुस्पष्टं शास्त्रं किञ्चित् फ्रेम्वर्क् व्याकरणशास्त्रेण दत्तमस्ति। तदाधारेण विभिन्नान् समासान् सम्पाद्य एव कालिदासादयः ये साहित्यकाराः सन्ति ते महद् यशः प्राप्तवन्तः सन्ति। संस्कृतभाषायाः यत्किमपि सौन्दर्यमस्ति तस्य महान् अंशः समासकारणेन वर्तते। समासानां विभिन्नाः प्रकाराः अपि भवन्ति। एवञ्च समासेन कथं, समासः इत्युक्ते संक्षेपः इत्येव समासशब्दस्यपि अर्थः। अतः इदानीम् उदाहरणार्थं देवस्य पुत्रः, देवपुत्रः इति कश्चन समासः अस्ति। इदानीं देवस्य पुत्रः इत्यत्र देवशब्दः अस्ति, पुनः स्य प्रत्ययः, तस्य अर्थः सम्बन्धः इति, एवञ्च पुत्रशब्दः अपि अस्ति। किन्तु देवपुत्र इत्यत्र स्य प्रत्ययः कुत्रापि न दृश्यते, किन्तु तस्य अर्थः स्वयमेव बुध्यते। एतादृशी काचित् विशिष्टा शक्तिः समासे भवति। चमत्कृतिः अपि समासैः तदर्थमेव क्रियते। वस्तुतः बहुत्र श्रूयते संस्कृतभाषा कठिना, शीघ्रं न ज्ञायते, पद्यानां श्लोकानाम् अर्थान् वयं शीघ्रं ज्ञातुं न शक्नुमः। बहूनां वैयाकरणानां चिन्तनमस्ति। तत्र प्रायः संस्कृतभाषायाः शीघ्रबोधे क्लेशजनकभागः यः अस्ति सः एकः अस्ति समासः, अपरः अस्ति सन्धिः। यदि सन्धेः सम्यक् ज्ञानं वयं प्राप्नुमः, समासानां यदि सम्यक् बोधः भवति, तर्हि तदनन्तरं संस्कृतभाषा अत्यन्तं प्रसन्ना अस्ति। अतः इदानीं या भाषा मया उच्यमाना अस्ति सा प्रायः सन्धिसमासविरहिता वर्तते। अत्यन्तं स्वाभाविकाः एव समासाः अत्र स्वीकृताः सन्ति। एवञ्च सन्धिः अपि स्वल्पः एव क्रियते मया, तेन शीघ्रबोधः भवति। एवञ्च विभिन्नाः समासाः पुनः अत्र उक्ताः सन्ति। अन्ते वाक्यं किं भवति, वाक्यस्तरे अपि व्याकरणशास्त्रं चिन्तनं करोति। यतोहि वाक्यमपि शब्दः एव, आरम्भे एव मया उक्तम्। अतः साधुशब्दानाम् उपदेशः एव व्याकरणशास्त्रस्य प्रयोजनम्। अतः वाक्यस्य चिन्तनमपि व्याकरणशास्त्रे भवति। वाक्यम् इत्युक्ते केवलं शब्दानां समूहः न, किन्तु परस्पर अन्वितानां पदानां समूहः वाक्यं भवति। अतः वाक्ये यानि पदानि सन्ति तेषां परस्पर अन्वयः कीदृशः अस्ति इत्यस्य चिन्तनं वाक्यस्तरे भवति। कारक, विभक्ति इत्यादि विषयाः अस्मिन् विषये चिन्तिताः भवन्ति। इत्थं व्याकरणशास्त्रं त्रिषु स्तरेषु वर्तते। वर्णस्तरे अपि व्याकरणनियमाः सन्ति, पदस्तरे अपि सन्ति, पुनः वाक्यस्तरे अपि व्याकरणनियमाः सन्ति। एवम् एतेषु त्रिषु स्तरेषु वर्तमानाः ये नियमाः सन्ति तेषां सम्यक् ज्ञानं भवति चेत् वयं साधूनां शब्दानां प्रयोगे, अवबोधने च, बोधे च क्षमाः भवामः। एतद् सर्वमपि व्याकरणशास्त्रस्य एकं सामान्यं परिचयम् अहं भवतां पुरतः उपस्थापितवान् अस्मि। इदानीं प्रकाश्जी यथा वदति तदनुसारं वयं कुर्मः। किं करणीयं प्रकाश्जी? केचन प्रश्नाः यदि स्युः तर्हि स्वीकर्तुं शक्यन्ते, अथवा वयम् अत्रैव पूर्णमपि कर्तुं शक्नुमः। भवान् यथा लिखति तदनुसारम् अहं करोमि। भवान् कमेण्ट् द्वारा मां ज्ञापयतु किं करणीयम् इदानीं।
अस्तु, मन्ये अत्र पूर्णमेव कुर्मः विषयम्। एकं व्याकरणस्य शास्त्रस्य एकं सामान्यं स्वरूपं श्रोतॄणां पुरतः आनेतुं कञ्चित् स्वल्पं यत्नं अहं कृतवान् अस्मि। यदि केचन विद्वांसः अत्र शृण्वन्तः स्युः, यदि कोऽपि दोषः मया, यतोहि शास्त्रं महत् वर्तते, मम बुद्धिः LPSC वर्तते, अतः यदि तत्र कोऽपि प्रतिपादने कोऽपि दोषः स्यात् तर्हि अहं क्षन्तव्यः। एवञ्च सर्वेपि भवन्तः सावधानतया मम व्याख्यानम् अशृण्वन् तदर्थम् अहं धन्यताम् अनुभवामि। एवञ्च एतादृश सम्यक् समीचीनम् उपक्रमं प्रकाशरञ्जनमहोदयः चालयति। सः अस्माकं छात्रः इति अस्माकमपि गौरवं वर्तते। एवञ्च सः इदानीम् अन्यत्र अस्ति, जयपुरे कार्यरतः अस्ति, किन्तु अस्माकं विषये चिन्तयति। एतद् अस्माकम् अत्यन्तं मोदास्पदम् एतद् वर्तते। तर्हि सर्वेपि प्रकाशाय अपि मम भूयः शुभकामनाः सन्ति। एवञ्च अत्रैव वयम् एतद् व्याख्यानं पूर्णं कुर्मः। भवतु, जयतु सोमनाथः। यतोहि अहं सोमनाथभूमौ निवसामि, अतः जयतु सोमनाथः, जयतु संस्कृतं, जयतु भारतं। धन्यवादः।